जगद्धात्री नमस्तुभ्यं विष्णुश्च प्रियवल्लभे यतो ब्रह्मादयो देवाः सृष्टिस्थित्यन्तकारिणः नमस्तु रसि कल्याणी नमो विष्णुप्रिये शुभे नमो मोक्षप्रदे देवी नमः सम्पत्प्रदायिके तुलसी पातु मां नित्यं सर्वापद्भ्योऽपि सर्वदा कीर्तितापि स्मृता वापि पवित्र यदि मानवम् नमामि शिरसा देवीं तुलसीं विलसत्तनुम् यां दृष्ट्वा पापिनो मत्या मुच्यन्ते सर्वकिल्बिषात् तुलस्या रक्षितं सर्वं जगदेतच्चराचरम् या विनिहन्ति पापानि दृष्ट्वा वा पापिभिर्नरैः नमस्तुलस्यदितरां यस्यै बद्धाञ्जलिं कलौ कलयन्ति सुखं सर्वं श्रियो वैश्यास्तथा परे तुलस्यानापरं किञ्चित् दैवतं जगतीतले यथा पवित्रिदो लोको विष्णुसंज्ञेन वैष्णवः तुलस्याः पल्लवं विष्णोः शिरस्यारोपितं कलौ आरोपयति सर्वाणि श्रेयांसि वरमस्तके तुलस्यां सकला देवा वसन्ति सततं यतः अतस्तामर्चयेल्लोके सर्वान् देवान् समर्चयन् नमस्तुलसि सर्वज्ञे पुरुषोत्तम वल्लभे पाहि मां सर्वपापेभ्यः सर्वसम्पत्प्रदायिके इति स्तोत्रम् पुरा गीतम् पुण्डरीकेण धीमता विष्णुमर्चयता नित्यम् शोभनैस्तुलसीदलैः तुलसी श्रीमहालक्ष्मीर्विद्या विद्या यशस्विनी धर्म्या धर्मानना देवी देवी देवमनः प्रिया लक्ष्मी प्रिय सखी देवी द्यौर्भूविरचराचला षोडशैतानि नामानि तुलस्याः कीर्तयन् नरः लभते सुतराम् भक्तिमन्ते विष्णुपदम् लभेत् तुलसी भूर्महालक्ष्मी पद्मी श्रीहरिप्रिया तुलसी श्री सखि शुभे पापहारिणि पुण्यदे नमस्ते नारदनुते नारायण मनः प्रिये इति श्रीपुण्डरीककृतम् तुलसी स्तोत्रम् सम